अथ श्रीबाला अष्टोत्तरशतनामस्तोत्रम्। कल्याणी त्रिपुरा बाला माया त्रिपुरसुन्दरी सुन्दरी सौभाग्यवती क्लींकारी सर्वमङ्गला ह्रींकारी स्कन्धजननी परा पञ्चदशाक्षरी त्रिलोकी मोहनाधीशा सर्वेशी सर्वरूपिणी सर्वसंक्षोभिणी पूर्णा नवमुद्रेश्वरी शिवा अनङ्गकुसुमाख्याता अनङ्गा भुवनेश्वरी जप्या स्तव्या श्रुतिर्निता नित्यक्लीनामृतोद्भवा मोहिनी परमानन्दा कामेशतरुणाकला कलावती भगवती पद्मरागकिरीटिनी सौगन्धिनी सरिद्वेणी मन्त्रिणी मन्त्ररूपिणी तत्त्वत्रयी तत्त्वमयी सिद्धा त्रिपुरवासिनी श्रीमतिश्च महादेवी कौलिनी परदेवता कैवल्यरेखावशिनी सर्वेशी सर्वमातृका विष्णुस्वसा देवमाता सर्वसम्पत्प्रदायिनी किङ्करी माता गीर्वाणी सुरापानानुमोदिनी आधाराहितपत्नीका स्वाधिष्ठानसमाश्रया अनाहताब्जनिलया मणिपुरा समाश्रया आज्ञापद्मासनासीना विशुद्धस्थलसंस्थिता अष्टात्रिंशत्कलामूर्ति सुषुम्ना चारुमध्यमा योगेश्वरी मुनिध्येया परब्रह्मस्वरूपिणी चतुर्भुजा चन्द्रचूडा पुराणागमरूपिणी ऐंकारादिर्महाविद्या पञ्चप्रणवरूपिणी भूतेश्वरी भूतमयी पञ्चाशद्वर्णरूपिणी षोडान्यास महाभूषा कामाक्षी दशमातृका आधारशक्तिः तरुणी लक्ष्मीः त्रिपुरभैरवी शाम्भवी सच्चिदानन्दा सच्चिदानन्दरूपिणी माङ्गल्यदायिनी मान्या सर्वमङ्गलकारिणी योगलक्ष्मीः भोगलक्ष्मीः राज्यलक्ष्मीः त्रिकोणगा सर्वसौभाग्यसम्पन्ना सर्वसम्पत्तिदायिनी नवकोणपुरावासा बिन्दुत्रयसमन्विता नाम्नामष्टोत्तरशतं पठिन्यासा समन्वितं सर्वसिद्धिमवाप्नोति साधकोऽभीष्टमाप्नुयात्। इति श्रीरुद्रयामलतन्त्रे उमामहेश्वरसंवादे श्रीबाला अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।